Okay, so we have stopped at the fourth path of 18. Vakyamuktvā gatastada वाक्यमुक्त्वा गतस्तदा prapya chastrani deveshat प्राप्य शास्त्राणि देवेशाद् Vishvamitro महाबलः विश्वामित्रो महाबलः दर्पेण महता युक्तः दर्पेण महता युक्तः दर्पपूर्णो भवत्तदा दर्पपूर्णो भवत्तदा विवर्धमानो वीर्येण विवर्धमानो वीर्येण समुद्र इव पर्वणि समुद्र इव पर्वणि हतं मेने तदा राम हतं मेने तदा राम वसिष्ठमृषि सत्तमम् वसिष्ठमृषि सत्तमम् ततो गत्वाश्रमपदम् ततो गत्वाश्रमपदम् मुमोचास्त्राणि पार्थिवः मुमोचास्त्राणि पार्थिवः यैस्तत्तपोवनं नाम यैस्तत्तपोवनन्नाम निर्दग्धं चास्त्र तेजसा निर्दग्धं चास्त्र तेजसा उदीर्यमाणमस्त्रं तत् उदीर्यमाणमस्त्रं तत् विश्वामित्रस्य धीमतः विश्वामित्रस्य धीमतः दृष्ट्वा विप्रधृता भीताः दृष्ट्वा विप्रद्रुता भीताः मुनयः शतशो दिशः मुनयः शतशो दिशः D6 यानि देवेषु चास्त्राणि दानवेषु महर्षिषु गन्धर्वयक्षरक्षसु प्रतिभान्तु ममानघ तव प्रसादाद्भवतु देवदेव ममेप्सितम् एवमस्त्विति देवेशः वाक्यमुक्त्वा गतस्तदा प्राप्य चास्त्राणि देवेशाद् विश्वामित्रो महाबलः दर्पेण महता युक्तः दर्पपूर्णो भवत्तदा विवर्धमानो वीर्येण समुद्र इव पर्वणि हतं मेने तदा राम वसिष्ठं ऋषिसत्तमम् ततो गत्वाश्रमपदं मुमोचास्त्राणि पार्थिवः यैस्तत्तपोवनन्नाम निर्दग्धं चास्त्र तेजसा उदीर्यमाणमस्त्रं तद् विश्वामित्रस्य धीमतः दृष्ट्वा विप्रधृता भीताः मुनयः शतशो दिशः. Thank you, Sajidji. Let all the mystic missiles that are known to gods, demons, and great seers, as well as to Gandharvas, Yakshas, and augurs, flash before my mind's eye, O sinless one. Let consummation sought by me be achieved by your grace, O God of gods. Uttering the words, let it be so, Lord Shiva, the supreme ruler of gods, forthwith departed. Receiving the mystic missiles and weapons from Lord Shiva, the paramount ruler of gods, the very mighty Vishwamitra, who was already full of great pride, was now puffed up with arrogance and swelling with power as the ocean on the full moon. He took Vasishtha, the foremost of seers, to be dead at that moment, O Rama. Proceeding to the site of the hermitage, the king then discharged mystic missiles and weapons by which the said grove in which austerities were being practiced began to be consumed through the fire of the missiles. Alarmed to see those missiles being discharged by the talented Vishwamitra, the hermits escaped in their hundreds in various directions. यानि देवेषु चास्त्राणि दानवेषु महर्षिषु गन्धर्वयक्षरक्षसु प्रतिभान्तु ममानघ तव प्रसादाद्भवतु देवदेव ममेप्सितम् एवमस्त्विति देवेशः वाक्यमुक्त्वा गतस्तदा प्राप्य चास्त्राणि देवेशात् विश्वामित्रो महाबलः
दर्पेण महता युक्तः दर्पपूर्णो भवत्तदा विवर्धमानो वीर्येण समुद्र इव पर्वणि हतं मेने तदा राम वसिष्ठमृषि सत्तमं ततो गत्वाश्रमपदं मुमोचास्त्राणि पार्थिवः यैस्तत्तपोवनं नाम निर्दग्धं चास्त्र तेजसा उदीर्यमाणमस्त्रं तत् विश्वामित्रस्य धीमतः दृष्ट्वा विप्रधृता भीताः मुनयः शतशो दिशः. Okay, next is Radha Krishnan ji. Next 6. वसिष्ठस्य च ये शिष्याः वसिष्ठस्य च ये शिष्याः ये च वै मृगपक्षिणः ये च वै मृगपक्षिणः विद्रवन्ति भयात् भीताः विद्रवन्ति भयात् भीताः नानादिग्भ्यः सहस्रशः नानादिग्भ्यः सहस्रशः वसिष्ठस्याश्रमपदम् वसिष्ठस्याश्रमपदम् शून्यमासीन्महात्मनः शून्यमासीन्महात्मनः मुहूर्तमिव निःशब्दम् मुहूर्तमिव निःशब्दम् आसीदीरिणसन्निभम् आसीदीरिणसन्निभम् आसीदीर्ण आसीदीरिणसन्निभम् आसीदीर्णसन्निभम् वदतो वै वसिष्ठस्य वदतो वै वसिष्ठस्य मा भैरिति मुहुर्मुहुः मा भैरिति मुहुर्मुहुः नाशयाम्यद्य गाधेयम् नाशयाम्यद्य या गाधेयम् नीहारमिव भास्करः नीहारमिव भास्करः एवमुक्त्वा महातेजाः एवमुक्त्वा महातेजाः वसिष्ठो जपतां वरः वसिष्ठो जपतां वरः विश्वामित्रं तदा वाक्यम् विश्वामित्रं तदा वाक्यम् सरोषमिदमब्रवीत् सरोषमिदमब्रवीत् आश्रमं चिरसंवृद्धम् आश्रमं चिरसंवृद्धम् यद्विनाशितवानसि यद्विनाशितवानसि दुराचारो हि यन्मूढः दुराचारो हि यन्मूढः तस्मात् त्वन्न भविष्यसि तस्मात् त्वन्न भविष्यसि इत्युक्त्वा परमक्रुद्धः इत्युक्त्वा परमक्रुद्धः दण्डमुद्यम्य सत्वरः दण्डमुद्यम्य सत्वरः विधूम इव कालाग्निः विधूम इव कालाग्निः यमदण्डमिवापरम् यमदण्डमिवापरम् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे वाल्मीकीये आदिकाव्ये बालकाण्डे पञ्चपञ्चाशः सर्गः हरि ओम् तत्सत् पञ्चपञ्चाशत् सर्गः हरि ओम् तत्सत् वसिष्ठस्य च ये शिष्याः वसिष्ठस्य च ये शिष्याः वसिष्ठस्य च ये शिष्याः ये च वै मृगपक्षिणः विद्रवन्ति भयात् भीताः नानादिग्भ्यः सहस्रशः वसिष्ठस्याश्रमपदं शून्यमासीन्महात्मनः मुहूर्तमिव निःशब्दम् आसीदीरिणसन्निभम्
वदतो वै वसिष्ठस्य मा भैरिति मुहुर्मुहुः नाशयाम्यद्य गाधेयम् निर्वाणमिव भास्करः एवमुक्त्वा महातेजाः वसिष्ठो जपतां वरः विश्वामित्रं तदा वाक्यं सरोषमिदमब्रवीत् आश्रमं चिरसंवृद्धं यद्विनाशितवानसि दुराचारो हि यन्मूढः तस्मात् त्वं न भविष्यसि इत्युक्त्वा परमक्रुद्धः दण्डमुद्यम्य सत्वरः विधूम इव कालाग्निः यमदण्डमिवापरम् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे पञ्चपञ्चाशत् सर्गः ॐ तत्सत् हरि ओम् Thank you, Radha Krishnanji. Afraid of the danger, whatever pupils of Vasishtha and whatever beasts or birds there were in his hermitage fled in their thousands from the various quarters. The sight of the hermitage of the mighty Vasishtha turned desolate. In an hour or so, it became noiseless and looked barren, as it were, in spite of Vasishtha repeatedly calling out, "Don't be afraid. I shall presently make short work of my Vishwamitra, the son of Gadi, as the sun dispels fog." Saying so, the exceptionally glorious Vasishtha, the foremost of ascetics, then angrily addressed the following words to Vishwamitra: "Since you have made havoc of my hermitage, fostered for long, and inasmuch as you are a wicked fool, you will cease to be what you are." Saying so, and hurriedly lifting a staff, which looked like another rod of Yama, Vasishtha stood highly enraged, like the smokeless fire raging at the time of universal destruction. Thus ends Canto 55 in the Balakanda of the glorious Ramayana of Valmiki, the work of a rishi in the oldest epic. Vasishthasya cha ye shishyaha ye cha vai mrugapakshinaha vidravanti bhayadhitaha नानादिभ्यः सहस्रशः वसिष्ठस्याश्रमपदं शून्यमासीन्महात्मनः मुहूर्तमिव निःशब्दम् आसीद्दीर्णसन्निभम् वदतो वै वसिष्ठस्य मा भैरिति मुहुर्मुहुः नाशयाम्यद्य गाधेयम् नीहारमिव भास्करः एवमुक्त्वा महातेजाः वसिष्ठो जपतां वरः विश्वामित्रं तदा वाक्यं सरोषमिदमब्रवीत् आश्रमं चिरसंवृद्धं यद्विनाशितवानसि दुराचारो हि यन्मूढः तस्मात् त्वन्न भविष्यसि इत्युक्त्वा परमक्रुद्धः दण्डमुद्यम्य सत्वरः विधूम इव कालाग्निः यमदण्डमिवापरम् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे पञ्चपञ्चाशत् सर्गः हरि ओम् तत्सत् श्री सीतारामचन्द्रार्पणमस्तु. There is immense krupa. We have sailed through the 55th. Let's get into 56 immediately. Sajeev ji. Let's start. एवमुक्तो वसिष्ठेन एवमुक्तो वसिष्ठेन विश्वामित्रो महाबलः विश्वामित्रो महाबलः आग्नेयमस्त्रमुद्दिश्य तिष्ठ तिष्ठेति चाब्रवीत् तिष्ठतिष्ठेति चाब्रवीत् ब्रह्मदण्डं समुद्यम्य ब्रह्मदण्डं समुद्यम्य कालदण्डमिवापरम् वसिष्ठो भगवान् क्रोधात्. So ending. वसिष्ठो भगवान् क्रोधात् इदं वचनमब्रवीत्. छत्रबन्धो स्थितोऽस्म्येषः
क्षत्रबन्धो स्थितोऽस्मेष्यः यद्बलं तद्विदर्शय यद्बलं विदर्शय आशयाम्यद्यते दर्पम् नाशयाम्यद्यते दर्पम् शस्त्रस्य तव गाधिज शस्त्रस्य तव गाधिज वचते क्षत्रियबलम् वचते क्षत्रियबलं बलम् क्वचते क्षत्रियबलं क्वच ब्रह्मबलं महत् क्वच ब्रह्मबलं महत् पश्य ब्रह्मबलं दिव्यम् पश्य ब्रह्मबलं दिव्यम् मम क्षत्रियपांसन मम क्षत्रियपांसन तस्यास्त्रङ्गाधिपुत्रस्य तस्यास्त्रङ्गाधिपुत्रस्य घोरमाग्नेयमुत्तमम् घोरमाग्नेयमुत्तमम् ब्रह्मदण्डेन तच्छान्तम् ब्रह्मदण्डेन तच्छान्तम् अग्नेर्वेगैवाम्भसा अग्नेर्वेग इवाम्बसा वारुणं चैव रौद्रं च वारुणं चैव रौद्रं च ऐन्द्रं पाशुपतं तथा ऐन्द्रं पाशुपतं तथा ऐशिकं चापि चिक्षेप ऐशिकं चापि चिक्षेप कुपितो गाधिनन्दनः कुपितो गाधिनन्दनः एवमुक्तो वसिष्ठेन विश्वामित्रो महाबलः आग्नेयमस्त्रमुद्दिश्य तिष्ठ तिष्ठेति चाब्रवीत् ब्रह्मदण्डं समुद्यम्य कालदण्डमिवापरं वसिष्ठो भगवान् क्रोधात् इदं वचनमब्रवीत् क्षत्रबन्धो स्थितोऽस्म्येषः यद्बलं तद्विदर्शय नाशयाम्यद्यते दर्पं शस्त्रस्य तव गाधिज क्वच ते क्षत्रियबलं क्वच ब्रह्मबलं महत् पश्य ब्रह्मबलं दिव्यं मम क्षत्रियपांसन तस्यास्त्रङ्गाधिपुत्रस्य घोरमाग्नेयमुत्तमं ब्रह्मदण्डेन तच्छान्तम् अग्नेर्वेग इवाम्भसा वारुणं चैव रौद्रं च ऐन्द्रं पाशुपतं तथा ऐशिकं चापि चिक्षेप कुपितो गाधिनन्दनः। Thank you, Sachirji. Aiming a missile presided over by the god of fire, when challenged as aforesaid by Vasishtha, the very mighty Vishwamitra said, "Stay a while, wait a bit." Steadily uplifting his Brahmanical staff, which looked like another rod of Yama, the almighty Vasishtha angrily spoke as follows: "Here I stand, O unworthy Kshatriya. Pray, exhibit whatever might you possess. I shall crush your pride as well as the pride of your weapons today, O son of Gadi. What account is your martial strength when compared to the great power of a Brahmana? Behold my divine Brahmanical power, O disgrace to the Kshatriyas." That terrible and excellent missile, presided over by the god of fire and hurled by the celebrated son of Gadi, was neutralized by the Brahmanical staff of Vasishtha, as the fury of a fire is counteracted by water. The enraged son of Gadi discharged a missile presided over by Varuna, the god of water, as well as another presided over by Rudra, the god of destruction, nay, a third presided over by Indra, the ruler of gods, and fourth presided over by Lord Shiva, the protector of the Jiva, which has been likened to the beast because of its bondage, as also the one made of a reed. My God. So Vishwamitra. So this is like the ego class. Okay. Wow. Evamukto vasishtena Vishwamitro mahabalah Agneyamastramuddishya Tishtha tishtheti chabravit Brahmadandam samudyamya Kaladandamivaparam Vasishtho Bhagavan Krodhat Idam vachanam abravit
क्षत्रबन्धो स्थितोऽस्म्येषः यद्बलं तद्विदर्शय नाशयाम्यद्य ते दर्पं शस्त्रस्य तव गाधिज क्व च ते क्षत्रियबलं क्व च ब्रह्मबलं महत् पश्य ब्रह्मबलं दिव्यं मम क्षत्रियपांसन तस्यास्त्रङ्गाधिपुत्रस्य घोरमाग्नेयमुत्तमम् ब्रह्मदण्डेन तच्छान्तम् अग्नेर्वेगैवाम्भसा वारुणं चैव रौद्रं च ऐन्द्रं पाशुपतं तथा ऐशिकं चापि चिक्षेप कुपितो गाभिनन्दनः। लक्ष्मीजी। So that paragraph is of 7. Do all that 7 together. Manavam mohanam chaiva मानवं मोहनं चैव Gandharvam swapanam tatha गान्धर्वं स्वापनं तथा Jrumbhanam madanam chaiva जृम्भणं मादनं चैव Santapana vilapane सन्तापनविलापने Shoshanam dharanam chaiva शोषणं दारणं चैव Santapana vilapane सन्तापनविलापने Sorry. Shoshanam dharanam chaiva शोषणं दारणं चैव Vajramastram sudurjayam वज्रमस्त्रं सुदुर्जयम् Brahmapasham kalapasham ब्रह्मपाशं कालपाशं Varunam pashameva cha वारुणं पाशमेव च Vinakamastra daitam पिनाकमस्त्रं च दयितं Cha is not there. पिनाकमस्त्रं दयितं Correct. Shushkardre ashani tatha शुष्कार्द्रे अशनी तथा Dandastramata paishacham दण्डास्त्रमथ पैशाचं Kraunchamastra tathaiva cha क्रौञ्चमस्त्रं तथैव च Karmachakram kalachakram धर्मचक्रं कालचक्रं Vishnuchakram tathaiva cha विष्णुचक्रं तथैव च Vayavyam mathanam chaiva वायव्यं मथनं चैव Astram hayashirastatha अस्त्रौ हयशिरस्तथा Shaktidvayam cha chikshepa शक्तिद्वयं च चिक्षेप Kankalam musalam tatha कङ्कालं मुसलं तथा Vaidyadharam mahastram cha वैद्याधरं महास्त्रं च कालास्त्रमथ दारुणम् कालास्त्रमथ दारुणं त्रिशूलमस्त्रं घोरं च त्रिशूलमस्त्रं घोरं च कापालमथ कङ्कणम् कापालमथ कङ्कणम् एतान्यस्त्राणि चिक्षेप एतान्यस्त्राणि चिक्षेप सर्वाणि रघुनन्दन सर्वाणि रघुनन्दन वसिष्ठे जपतां श्रेष्ठे वसिष्ठे जपतां श्रेष्ठे तदद्भुतमिवाभवत् तदद्भुतमिवाभवत् तानि सर्वाणि दण्डेन तानि सर्वाणि दण्डेन ग्रसते ब्रह्मणः सुतः ग्रसते ब्रह्मणः सुतः मानवं मोहनं चैव गान्धर्वं स्वापनं तथा जृम्भणं मादनं चैव सन्तापनविलापने
शोषणं दारणं चैव वज्रमस्त्रं सुदुर्जयं ब्रह्मपाशं कालपाशं वारुणं पाशमेव च पिनाकमस्त्रं दयितं शुष्कार्द्रे अशनी तथा दण्डास्त्रमथ पैशाचं क्रौञ्चमस्त्रं तथैव च धर्मचक्रं कालचक्रं विष्णुचक्रं तथैव च वायव्यं मथनं चैव अस्त्रं हयशिरस्तथा शक्तिद्वयं च चिक्षेप कंकालं मुसलं तथा वैद्याधरं महास्त्रं च कालास्त्रमथ दारुणं त्रिशूलमस्त्रं घोरं च कापालमथ कङ्कणम् एतान्यस्त्राणि चिक्षेप सर्वाणि रघुनन्दन वसिष्ठे जपतां श्रेष्ठे तदद्भुतमिवाभवत् तानि सर्वाणि दण्डेन ग्रसते ब्रह्मणः सुतः. In the second round, do two more, then I'll read the meaning. Teshu shanteshu brahmastram तेषु शान्तेषु ब्रह्मास्त्रम् क्षिप्तवान् गाधिनन्दनः क्षिप्तवान् गाधिनन्दनः तदस्त्रमुद्यतं दृष्ट्वा तदस्त्रमुद्यतं दृष्ट्वा देवासाग्निपुरोगमाः देवास्साग्निपुरोगमाः देवर्षयश्च सम्भ्रान्ताः देवर्षयश्च सम्भ्रान्ताः गन्धर्वासमहोरगाः सर्वाः समहोरगाः त्रैलोक्यमासीत् सन्त्रस्तम् त्रैलोक्यमासीत् सन्त्रस्तम् सन्त्रस्तम् त्रैलोक्यमासीत् सन्त्रस्तम् ब्रह्मास्त्रे समुदीरिते ब्रह्मास्त्रे समुदीरिते तेषु शान्तेषु ब्रह्मास्त्रं क्षिप्तवान् गाधिनन्दनः तदस्त्रमुद्यतं दृष्ट्वा देवास्साग्निपुरोगमाः देवर्षयश्च सम्भ्रान्ताः गन्धर्वाः समहोरगाः त्रैलोक्यमासीत् सन्त्रस्तं ब्रह्मास्त्रे समुदीरिते. Thank you, Lakshmiji. Let's read the meaning now. He then hurled, O son of Raghu, at Vasishtha, the foremost of ascetics, all the following missiles. The one presided over by Swayambhu Manu, also another possessing the virtue of stupefying the person aimed at, another presided over by Gandharvas, even so missile inducing sleep, another that induces yawning, still another that inebriates the person against whom it is directed, as well as couple of missiles that severally torment by heating and the melt the object aimed at, still another that dries up by sucking its moisture, as well as a missile that rends the object aimed at, a missile presided over by Indra's thunderbolt, a missile which is so very difficult to prevail against, a missile presided over by Brahma's noose, another presided over by the noose of Kala, the god of death, as well as a missile presided over by the noose of Varuna, the missile known by the name of Pinaka, beloved of Lord Shiva. Also the two kinds of Indra's thunderbolts, dry as well as wet. A missile presided over by Yama, the god of punishment, another presided over by Pishachas, as well as a missile presided over by Krauncha, the missiles presided over by the discuses of Dharma, the god of virtue, Kala, the time, as well as Vishnu, as also a missile presided over by the wind god, another that kills by churning, and the one presided over by Lord Hayagriva, a manifestation of Lord Vishnu, credited with the head of a horse. The two kinds of javelins, the missiles known by the name of Kankala and Musala, and the great missile presided over by Vidyadharas, heavenly artists, and then the terrible missile presided over by Kala, nay, the fearful missile popularly known as the Trident, and the missiles known by the aims of Kapala and Kankana.
The wonder of it, however, was that Vasishtha, the son of Brahma, neutralized them all by the means of his staff alone. My God, reading the names we got tired, but look at Brahmana's tapas shakti. The aforesaid missiles having been rendered ineffectual, Vishwamitra, son of Gathi, discharged Brahmastra, a missile presiding over by Brahma the creator. The gods, with the god of fire as their leader, the celestial sages and the Gandharvas, along with the eminent Nagas, were struck with awe to see that missile ready for being hurled. Nay, all the three worlds were alarmed when that said missile, presided over by Brahma, was fully discharged. Manavam mohanam chaiva gandharvam swapanam tatha jrumbhanam madanam chaiva santapana vilapane shoshanam naranam chaiva vajramastram sudurjayam brahma pasham kalapasham varunam pashameva cha पिनाकमस्त्रं दयितं शुष्कार्द्रे अशनी तथा दण्डास्त्रमथ पैशाचं क्रौञ्चमस्त्रं तथैव च धर्मचक्रं कालचक्रं विष्णुचक्रं तथैव च वायव्यं मथनं चैव अस्त्रं हयशिरस्तथा शक्तिद्वयं च चिक्षेप कङ्कालं मुसलं तथा वैद्याधरं महास्त्रं च कालास्त्रमथ दारुणं त्रिशूलमस्त्रं घोरं च कापालमथ कङ्कणम् एतान्यस्त्राणि चिक्षेप सर्वाणि रघुनन्दन वसिष्ठे जपतां श्रेष्ठे तदद्भुतमिवाभवत् तानि सर्वाणि दण्डेन ग्रसते ब्रह्मणः सुतः तेषु शान्तेषु ब्रह्मास्त्रं क्षिप्तवान् गाधिनन्दनः तदस्त्रमुद्यतं दृष्ट्वा देवासाग्निपुरोगमाः देवर्षयश्च सम्भ्रान्ताः गन्धर्वासमहोरगाः त्रैलोक्यमासीत् सन्त्रस्तं ब्रह्मास्त्रे समुदीरिते. Lalitama, 2 verses. तदप्यस्त्रं महाघोरं ब्राह्मं ब्राह्मेण तेजसा वसिष्ठो ग्रसते सर्वम् ब्रह्मदण्डेन राघव ब्रह्मास्त्रं ग्रसमानस्य वसिष्ठस्य महात्मनः त्रैलोक्यमोहनौ रौद्रम् रूपमासीत् सुदारुणम् तदप्यस्त्रं महाघोरं ब्राह्मं ब्राह्मेण तेजसा वसिष्ठो ग्रसते सर्वं ब्रह्मदण्डेन राघव ब्रह्मास्त्रं ग्रसमानस्य वसिष्ठस्य महात्मनः त्रैलोक्यमोहनौ रौद्रं रूपमासीत् सुदारुणम्. Vasishtha, however, neutralized even that exceptionally terrible Brahmastra in its entirety, including all its limbs, by his Brahmanical staff, combined with the Brahmanical spiritual glory, O sign of Raghu. While the mighty Vasishtha was consuming the Brahmastra, he assumed a most violent and fierce aspect that stupefied all the three worlds. Tadapyastram mahaghoram brahmam brahmena tejasa vasishtho grasate sarvam brahmadandena raghava brahmastram grasamanasya vasishthasya mahatmanah trailokya mohanam raudram rupamasit sudarunam. Nikhilaji, next to रोमकूपेषु सर्वेषु वसिष्ठस्य महात्मनः मरीच्यैव निष्पेतुः
अग्निर्धूमाकुलार्चिषः अग्निर्धूमाकुलार्चिषः प्राज्वलद्ब्रह्मदण्डश्च प्राज्वलद्ब्रह्मदण्डश्च वसिष्ठस्य करोद्यतः वसिष्ठस्य करोद्यतः विधूमैव कालाग्नेः विधूमैव कालाग्नेः यमदण्डैवापरः यमदण्ड इवापरः रोमकूपेषु सर्वेषु वसिष्ठस्य महात्मनः मरीच्यैव निष्पेतुः अग्निर्धूमाकुलार्चिषः प्राज्वलद्ब्रह्मदण्डश्च वसिष्ठस्य करोद्यतः विधूमैव कालाग्नेः यमदण्ड इवापरः. From all the pores of skin of the high soul Vasishtha shot forth like as many rays of fire enveloped in smoke, the smoke issuing from the extinguished Brahmastra. Even the Brahmanical staff raised in the hand of Vasishtha blazed forth like the smokeless fire of universal destruction, or like a second rod of Yama, the god of punishment. रोमकूपेषु सर्वेषु वसिष्ठस्य महात्मनः मरीच्यैव निष्पेतुः अग्निर्धूमाकुलार्चिषः प्राज्वलद्ब्रह्मदण्डश्च वसिष्ठस्य करोद्यतः विधूमैव कालाग्नेः यमदण्डैवापरः. Radha Krishnan ji, next to ततोस्तुवन्मुनिगणाः ततोस्तुवन्मुनिगणाः वसिष्ठं जपतां वरम् वसिष्ठं जपतां वरम् अमोघन्ते बलं ब्रह्मः अमोघं ते बलं ब्रह्मः तेजो धारय तेजसा तेजो धारय तेजसा निगृहीतस्त्वया ब्रह्मन् निगृहीतस्त्वया ब्रह्मन् विश्वामित्रो महाबलः विश्वामित्रो महाबलः अमोघन्ते बलं श्रेष्ठ अमोघं ते बलं श्रेष्ठ लोकाः सन्तु गतव्यथाः लोकाः सन्तु गतव्यथाः ततोस्तुवन्मुनिगणाः वसिष्ठं जपतां वरम् अमोघं ते बलं ब्रह्म तेजो धारय तेजसा निगृहीतस्त्वया ब्रह्मन् विश्वामित्रो महाबलः अमोघं ते बलं श्रेष्ठ लोकाः सन्तु गतव्यथाः. Thank you, Radha Krishnan ji. Whereupon hosts of sages glorified as follows Vasishtha, the foremost of ascetics. Unfailing is your might, O Holy One. Quench the fire of your person as well as of the Brahmanical staff by your own glory. The very mighty Vishwamitra has been tamed by you, O Holy Brahmana. Your power knows no failure. O noblest soul, let the worlds be rid of their agony. ततोस्तुवन्मुनिगणाः वसिष्ठं जपतां वरम् अमोघन्ते बलं ब्रह्मः तेजो धारय तेजसा निगृहीतस्त्वया ब्रह्मन् विश्वामित्रो महाबलः अमोघं ते बलं श्रेष्ठ लोकाः सन्तु गतव्यथाः. सचिव Next to एवमुक्तो महातेजाः एवमुक्तो महातेजाः शमं चक्रे महाबलः शमं चक्रे महाबलः विश्वामित्रो विश्वामित्रो विनिकृतः नो द्वित्वा विनिकृतः विश्वामित्रो विनिकृतः विनिश्वस्येदमब्रवीत् विनिश्वस्येदमब्रवीत् दिग्बलं क्षत्रियबलं
दिग्बलं क्षत्रियबलं ब्रह्मतेजो बलं बलम् ब्रह्मतेजो बलं बलम् एकेन ब्रह्मदण्डेन एकेन ब्रह्मदण्डेन विद्वा ओ, एकेन एकेन ब्रह्मदण्डेन सर्वास्त्राणि हतानि मे सर्वास्त्राणि हतानि मे Hmm. एवमुक्तो महातेजाः शमं चक्रे महाबलः विश्वामित्रो विनिकृतः विनिश्वस्येदमब्रवीत् दिग्बलं क्षत्रियबलं ब्रह्मतेजो बलं बलम् एकेन ब्रह्मदण्डेन सर्वास्त्राणि हतानि मे See? Pray to, in these words, the exceptionally glorious and mighty Vasishtha regained his natural calm, and heaving a deep sigh, the worsted Vishwamitra spoke as follows. Reproachful is the might of a Kshatriya. Even so, the strength proceeding from the glory of Brahmana is real strength. All my missiles stand neutralized by a single Brahmanical staff. एवमुक्तो महातेजाः शं चक्रे महाबलः विश्वामित्रो विनिकृतः विनिश्वस्येदमब्रवीत् दिग्बलं क्षत्रियबलं ब्रह्मतेजो बलं बलम् एकेन ब्रह्मदण्डेन सर्वास्त्राणि हतानि मे बालामा तदेतत् प्रसमीक्ष्याहम् तदेतत्क्षमवेश्याहम् प्रसन्नेन्द्रियमानसः प्रसन्नेन्द्रियमहानसः तपो महत्समास्थास्ये तपो महत्समास्तास्ये यद्वै ब्रह्मत्वकारणम् यद्वै ब्रह्मत्वाकरम् ततो ॐ तत्सत् ततेतत्क्षमवेश्याहम् प्रसन्नेत्रेन्द्रियमानसः तपो महत्समास्तास्ये यद्वैव ब्रह्मत्वारकम् ॐ तत्सत् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे पञ्चचाशः सर्वगः ॐ तत्सत् हरिः ओम् Thank you. Clearly perceiving this superiority of Brahmanical glory, therefore, I shall with my senses and mind purified undertake severe austerities that will enable me to attain Brahmanhood in this very life. Who says? Vishwamitra says, and he goes away. Thus ends the canto 56 in the Balakanda of the glorious Ramayana of Valmiki, the work of a rishi and the oldest epic. तदेतत् प्रसमीक्ष्याहं प्रसन्नेन्द्रियमानसः तपो महत्समास्थास्ये यद्वै ब्रह्मत्वकारणम् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे षट्पञ्चाशः सर्गः हरि ओम् तत्सत् श्री सीतारामचन्द्रार्पणमस्तु Om. Let's group up. Yes, we rushed through it, but we completed. Let's run into Devi Gitana. Om Purnamadav Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Shri Sita Ramachandra Arpanamastu Om. Harihi Om everyone. Thank you for joining. Yes, we are inching towards completion of our Bala.
हरि ओम वर्षा जी। हरि हरि ओम। ओम वर्षा जी। Thank you so Hari Om. much. Thank you. Hari Om. Thank you. Hari Om. हरि ओम